समाप्तस्तु यादस्मात्तकाले असुरयादिनां नवानां ग्रहाणां अत्यन्तानुकूल्यताबलसिद्धिरस्तो श्रीरमद्वितमानन्दाकन्दलं दुरसेवितं वदे हुल्लाककर्तारहं विश्वकर्माणमव्ययं प्राकारिकन्मुखात्मन्नाधारकाद्यामहरसय सकलकवस्तुवानादि समृद्ध्यर्थाष्टकाम्यादियाकृतबलसिद्धिरस्तो सकलकार्यानुकूलताबलसिद्धिरस्तो श्रीरामलिंगेश्वर दिव्य संपन्नाः अनुकूलताबलसिद्ध्यर्थं श्रीरामलिंगेश्वर स्वामी देवता अभिषेकम् अहं करिष्ये वन्दे शम्भो ज्ञानं చేసుకు नमस्कार वन्दे शम्भो अमापचन्द्रकरं वन्दे जगत्कारणो वन्दे वन्नकभूषणं मृगधरं वन्दे पशूनां पदं वन्दे शौर्यतटाङ्कवर्तिनेनो वन्दे मुखन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्कर श्री भवानी शंकर स्वामी देवत्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि ओम नमः शिवाय అనుకుంటూ వస్తూ ఉండాలి నమః శివాయ ఓం నమః శివాయ ఓం నమః భగవతే రుద్రాయ ఓం నమః